श्री गणेशाय नमः। श्री राम रक्षा स्तोत्र। श्री गणेशाय नमः। ओम अस्य श्री राम रक्षा स्तोत्र मंत्रस्य बुधकौशिक ऋषिः श्री सीतारामचंद्रो देवता अनुष्टुप् छन्दः सीता शक्तिः श्रीमद् हनुमान कीलकम्। श्री रामचंद्र प्रीत्यर्थे जप राम रक्षा स्तोत्र जिपे विनियोगः। अथ ध्यानम्। ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदल स्पर्धिनेत्रं प्रसन्नं वामाङ्गरूढसीता मुखकमलमिललोचनं निरदाभं नानालङ्कारदीप्तं ददतमुरुज दटामण्डनं रामचन्द्रम् इति ध्यानम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासीतूर्णधनुर्बाणपाणिं रक्तचरान्तकम् स्वलीलया जगत्त्रातु माविर्भूतमजं विभुं रामरक्षा पठेत् प्राज्ञो पापग्निं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रिय श्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जमदग्न्यजितः मध्यं पातु खरध्वंसी नाभिं जम्बवदाश्रयः सुग्रीवेश कटे पातु शक्तिनि हनुमत्प्रभुः उरुरघुत्तमः पातु रक्ष कुलविनाशकृत जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादौ विभीषणश्रीपादः पातु रामेऽखिलं वपुः एता रामबलोपेतां रक्षां यः सुकृती पठेत् स चिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारेण छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामाभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगज्जयत्रेकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य कारस्था सर्वसिद्धयः वज्रपञ्जरनामेद यो रामकवचं स्मरेत् अव्यहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान्यथा स्वप्ने रामरक्षामिमाहरः तथा लिखितवान् प्रातः प्रबुधो बुधकौशिकः आरामः कल्पवृक्षाणां विराम सकलापदाम् अभिराम श्रीलोकानां रामः श्रीमानसन प्रभु तरुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षौ चिरकृष्णजिनाम्बरो फलमूलाजिषिणो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथस्तैतो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मतां रक्षो कुलनिहन्तारो त्रायतां नो रघुत्तमौ आतसज्जधनुषा विशुस्पृशावक्षयाशुगनिषण्ड्रसरिगणौ रक्षणाय मम रामलक्ष्मावग्रतः पथि सदैव गच्छताम्
सन्नत्कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः। रामो दशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्ण कौसल्यो रघुत्तमः। वेदान्तवेद्यो यज्ञेश पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमेयपराक्रमः। इत्येतानि जपै नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामाभिर्वैर्न ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिरं। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः। श्रीराम रघुनन्दन राम राम श्रीराम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम शरणं भव राम राम। श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचरणौ वचसा गृह्णामि श्रीरामचरणौ शिरसा नमामि श्रीरामचन्द्रचरणं शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालु नार्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्। लोकाभिराम रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। आपदामपहर्तारं दातार सर्वसम्पदां लोकाभिराम श्रीराम भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानामर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमू रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। इति श्रीबुधकौशिक विरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्। श्री सीतारामचन्द्रार्पणमस्तु।